श्री गुरुभ्यो नमः। श्री वेदांत देशिक विरचित गरुडदण्डकस्य षष्ठः श्लोकः। एषा फलश्रुतिः। आदौ श्लोकानुसन्धानम्। षट्त्रिंशद्गुणचरणो नरपरिपाटी नवीनगुम्भगणः विष्णुरथदण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहम्। अत्र आहत्य षट् पदानि सन्ति। तत्र पदविभागं पश्यामश्चेत् षट्त्रिंशत् गणचरणः नरपरिपाटी नवीन गुम्भगणः विष्णुरथदण्डकः अयं विघटयतु विपक्षवाहिनी व्यूहम्। प्रतिपदार्थस्तावत् षट्त्रिंशत् गणचरणः अयं षट्त्रिंशत् इति संख्याविशेषः। अत्र गणः वर्णानां सङ्घातः गणः इति, चरणः पादसमन्वितः, नरपरिपाटी छन्दसि गणाः भवन्ति। तेषु नगणः रगणः इति गणद्वयसंयुक्तः इति नरपरिपाटी इति शब्दस्य अर्थः। नवीनः अभिनवः नूतनः इत्यर्थः। गुम्भगणः गुम्फितपदानां समूहः गुम्भगणः। विष्णुरथदण्डकः विष्णोः यानविशेषः रथः, तस्य दण्डकरूपः अयं विघटयतु विच्छेदनं करोतु विपक्षवाहिनी व्यूहम्। विपक्षः विरोधिनः शत्रवः, तेषां वाहिनी व्यूहं। वाहिनी नाम सेना, सेनायाः प्रहारार्थं रचितः कश्चन व्यूह अर्थात् व्यवस्थाविशेषः। तात्पर्यं तावत् अयं विष्णोः रथरूपस्य गरुडस्य दण्डकः, यश्च षट्त्रिंशत् गणैः बद्धः नगण रगण व्यवस्थया गुम्फितः विरोधिव्यूहान् विघटयतु नाशयतु इति अस्य श्लोकस्य फलितार्थः। श्लोकस्थान् कांश्चन विशेषान् परिशीलयामः अधुना। आदौ षट्त्रिंशत् इति या संख्या उल्लिखिता, अस्मिन् श्लोके सा च संख्या वेदोक्त षट्त्रिंशत् तत्त्वानि सूचयति इति। दण्डकस्थः एकैकोऽपि पादे षट्त्रिंशत् गणाः सन्ति, तैः समन्वितः इत्यनेन वेदानाम् आत्मरूपः गरुडः सर्वतत्त्वसमावेशी इति कवेराशयः। एवञ्च श्लोकोक्ता नर परिपाटी अर्थात् नगण रगणयोः व्यवस्था उच्चारणावसरे गरुड पक्षास्फालनध्वनिम् अनुकरोति इति। अथ च एवमुत्पन्नः यः ध्वनिः पूर्वश्लोकोक्तरीत्या भाङ्कार ध्वनिम् उत्पाद्य विरोधिनां दमनं करोति इति अवगन्तव्यः। पद्यानां छन्दसः परिशीलनेन ज्ञायते श्लोकोक्त षट्त्रिंशत् अक्षराणां गुम्फनम्, अक्षराणां मात्रां च परिशील्य प्रत्येकम् अक्षरत्रयस्य गणनिर्धारणं विधाय पश्यामश्चेत् श्लोकस्य आदौ नगणद्वयं, ततश्च श्लोकान्तपर्यन्तं रगणः दृश्यते। एषा व्यवस्था एव न र गण परिपाटी इति शब्देन उल्लिखिता श्लोके। प्रथम नगणद्वयेन वेदपुरुषस्य गरुडस्य पक्षास्फालनं द्योतितं, तदग्रे रगणस्य आवर्तनेन अर्थात् पुनः पुनः रगणः अनुवर्तते। तेन गरुडस्य उड्डयनकाले गतिसमन्वित पक्षप्रचालनं सङ्केतितम् इति अत्र विशेषः। अधुना गरुडदण्डकस्य सप्तमः अन्तिमश्च श्लोकः। अस्मिन्नपि श्लोके
श्लोकानुसन्धानस्य फलानि उक्तानि दण्डकप्रणेतुः चिह्नमपि दत्तं देशिकवर्येण अर्थात् कवेः हस्ताक्षरवत्। आदौ श्लोकानुसन्धानम्। विचित्रसिद्धिरसोऽयो वेङ्कटेश विपश्चिता गरुडध्वजतोषाय गीतो गरुडदण्डकः। पदविभागः इत्थं वर्तते। विचित्रसिद्धिदः सः अयं वेङ्कटेशविपश्चिता गरुडध्वजस्तोषाय गीतः गरुडदण्डकः इति। विचित्रसिद्धिदः विचित्रां सिद्धिं यद्वा विचित्राः सिद्धयः येन सेत्स्यन्ति यस्य अनुसन्धानेन सेत्स्यन्ति सोऽयं गरुडदण्डकः। विचित्रां सिद्धिं ददाति इति विचित्रसिद्धिदः सोऽयम् अयं च दण्डकः वेङ्कटेशविपश्चिता वेङ्कटनाथः वेङ्कटेशः इति देशिकवर्याणामेव नामान्तरं तेन विपश्चिता प्राज्ञेन अनेन गरुडध्वजतोषाय गरुडं ध्वजे रक्षति योऽयं श्रीमहाविष्णुः तं प्रसन्नं कर्तुं तस्य अनुग्रहाय तं तोषयितुमिति वा। गीतः रचितः गरुडदण्डकः तन्नामकं स्तोत्रं कृतम् इत्यर्थः। तात्पर्यं तर्हि दण्डकस्य अस्य अनुसन्धानेन विचित्रसिद्धयः सिद्ध्यन्ति। अस्य प्रणयनस्य कारणमुच्यते गरुडध्वजतोषाय इति। केन गीतः? वेङ्कटेशविपश्चिता। अत्र श्लोकस्तु सुलभावगाहि। एवं प्रथमपञ्चश्लोकैः गरुडवैभवम् अन्तिमश्लोकद्वयेन फलश्रुतिः ग्रन्थकर्तुः नामाङ्कनं च अस्माभिः दृष्टम्। अस्य एकैकस्यापि पदस्य अवगमनेन गरुडस्य वैभवं देशिकवर्यस्य भाषावैदुष्यं कल्पनाशक्तिः च बुध्यन्ते। एतादृशप्रभाववान् सर्वान् लोकान् रक्षतु विष्णुरथः गरुडः इति सम्प्रार्थ्य विरमामः। जय गरुडसुपर्ण। स्वस्ति। षट्त्रिंशद्गुणचरणो नरपरिपाटि नवीनगुम्भगणः विष्णुरथदण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहम्। विचित्रसिद्धिरसोऽयो वेङ्कटेश विपश्चिता गरुडध्वजतोषाय गीतो गरुडदण्डकः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय